హరే శ్రీనివాస. 56వ శ్లోకం. నిత్యాయ త్రిగుణాత్మనే పురజితే, నిత్యాయ త్రిగుణాత్మనే పురజితే కాత్యాయనీ శ్రేయసే, కాత్యాయనీ శ్రేయసే సత్యాయాది కుటుంబినే, సత్యాయాది కుటుంబినే మునిమనః ప్రత్యక్ష చిన్మూర్తయే, మునిమనః ప్రత్యక్ష చిన్మూర్తయే మాయా సృష్ట జగత్రయాయ, మాయా సృష్ట జగత్రయాయ सकलाम्नायान्त संचारिणे, सकलाम्नायान्त संचारिणे सायं ताण्डव संभ्रमाय जटिने, सायं ताण्डव संभ्रमाय जटिने सेयन्नति शम्भवे, सेयन्नति शम्भवे. నిత్యాయ త్రిగుణాత్మనే పురజితే కాత్యాయనీ శ్రేయసే సత్యాయాది కుటుంబినే మునిమనః ప్రత్యక్ష చిన్మూర్తయే మాయా సృష్ట జగత్రయాయ సకలామ్నాయాంత సంచారిణే సాయం తాండవ సంభ్రమాయ జటినే సేయన్నతి శంభవే. నిత్యం సోదర పోషణాయ సకలాం, నిత్యం సోదర పోషణాయ సకలాం ఉద్దిశ్య విత్తాశయా, ఉద్దిశ్య విత్తాశయా వ్యర్థం పర్యటనం కరోమి భవతః, వ్యర్థం పర్యటనం కరోమి భవతః సేవాన్న జానే విభో, సేవాన్న జానే విభో. మజ్జన్మాంతర పుణ్యపాకబలతః, మజ్జన్మాంతర పుణ్యపాకబలతః త్వం శర్వ సర్వాంతరः, त्वं शर्व सर्वान्तरः तिष्ठस्येव हितेन वा पशुपते, तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहं, ते रक्षणीयोऽस्म्यहम्. नित्यं सोदरपोषणाय सकलाम् उद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवा न जाने विभो. मज्जन्मान्तरपुण्यपाकबलतः त्वं शर्व सर्वान्तरः तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम्. एको वारिजबान्धवः, एको वारिजबान्धवः क्षितिनभो व्याप्तं तमो मण्डलं, क्षितिनभो व्याप्तं तमो मण्डलं भित्त्वा लोचनगोचरोऽपि भवति, भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः, त्वं कोटिसूर्यप्रभः. वेद्यः किन्न भवस्यहो घनतरं, वेद्यः किन्न भवस्यहो घनतरं कीदृग्भवेन्मत्तमः, कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते, तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव। साक्षात् प्रसन्नो भव। एको वारिजबान्धवः क्षितिनभो व्याप्तं तमो मण्डलं भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः। वेद्यः किन्न भवस्यहो घनतरं कीदृग्भवेन्मत्तमः। तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव। हंसः पद्मवनं समिच्छति यथा, हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः, नीलाम्बुदं चातकः। कोकः कोकनदप्रियं प्रतिदिनं, कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा, चन्द्रं चकोरस्तथा। चेतो वाञ्छति मामकं पशुपते, चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो, चिन्मार्गमृग्यं विभो। गौरीनाथ भवत्पदाब्जयुगलं, गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदं, कैवल्यसौख्यप्रदम्। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः। कोकः कोकनदप्रियं प्रतिदिनं चन्द्रश्चकोरस्तथा। चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो। गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। रोधस्तोयहृतश्रमेण पथिकः, रोधस्तोयहृतश्रमेण पथिकः छायान्तरोर्वृष्टितो, छायान्तरोर्वृष्टितो। भीतस्वस्थगृहं गृहस्थमतिथिः, भीतस्वस्थगृहं गृहस्थमतिथिः दीनः प्रभं धार्मिकं, दीनः प्रभं धार्मिकं। दीपं सन्तमसाकुलश्च शिखिनं, दीपं सन्तमसाकुलश्च शिखिनं शीतावृतस्त्वं तथा, शीतावृतस्त्वं तथा। चेतः सर्वभयापहं व्रजसुखं, चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्भोरुहं, शम्भोः पदाम्भोरुहम्। रोधस्तोयहृतश्रमेण पथिकः छायान्तरोर्वृष्टितो। भीतस्वस्थगृहं गृहस्थमतिथिः दीनः प्रभं धार्मिकम्। दीपं सं तमसाकुलश्च शिखिनं शीतावृतस्त्वं तथा। चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्भोरुहम्।